सकलां बाधां नाशयिष्याम्य संशयं स्वाहा मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तत्त्वत्पथं शुम्भनिशुम्भयोः स्वाहा अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति सैवे भक्त्या मम महात्म्यमुत्तमं स्वाहा न तेषां दुष्कृतं किञ्चित् दुष्कृतता न चापतः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं स्वाहा शत्रुतो न भयं तस्य तस्सुतो वा न राजतः न शस्त्रान्लजोयोगात् कदाचित् सम्भविष्यति स्वाहा तस्यामात्म्यं पठितव्यं समाहितः श्रोतव्यं श्री सदा भक्त्या परं स्वस्त्येन स्वाहा उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पादं महात्म्यं समये मम स्वाहा यत्रैतत्पठितं